प्रधानमंत्री श्री नरेंद्र मोदी अद्य राष्ट्रमंडल क्रीडा 2020 इत्यस्याः क्रीडायाः प्रतिभागिनां भारतीयदलेन सह आभासीयमाध्यमेन संवादं करिष्यति। प्रधानमन्त्रिणा सह संवादसमये क्रीडकानां प्रशिक्षकाः अपि भविष्यन्ति। संसदः प्रावृषः सत्रस्य तृतीय दिवसे अद्य लोकसभायां भारतीय अंटार्कटिक विधेयके चर्चा भविष्यति। राज्यसभायां ह्यः उपस्थापितः सामूहिक संहारस्य आयुधं तस्य च परिधान प्रणाल्याः संशोधन विधेयकम् इत्यस्मिन् अग्रे चर्चा भविष्यति। शिवसेनायाः विधायकाः अयोग्याः इति याचिका उपरि उच्चतमन्यायालये अद्य वादश्रवणं भविष्यति। उच्चतमन्यायालये अद्य उद्धवगणस्य याचिकायाम् अपि वादश्रवणं, यस्यां नवनिर्वाचितस्य अध्यक्षस्य राहुल नार्वेकरस्य निर्णये समाह्वानं कृतम्। देशस्य नैकभागेषु वृष्टेः जलाप्लवस्य च संकटम्। उत्तराखण्ड राज्ये अतिवृष्टेः रक्तसञ्चेतना, गुजराते अपि अतिवृष्टेः अनुमानम्। श्रीलंकायां भविष्यति राष्ट्रपतिपदाय निर्वाचनम्। राष्ट्रपति निर्वाचने रानिल विक्रमसिंघे, दुल्लास अल्लाहरुपेरुमा, अनुरा कुमारा दिसानायके इत्येतेषु त्रिषु नैर्वाचनिकी स्पर्धा भविष्यति। ब्रिटेन देशे कंजर्वेटिव नेतॄणां मतदानस्य निर्णायककालः अद्य। ह्यः चतुर्थचरणे ऋषि सुनकः 18,100 सह शीर्षस्थाने राजते। पेनी मॉर्डन्ट् 92 मताङ्कैः सह द्वितीयस्थाने, तत्रैव विदेशमन्त्री लिज ट्रूस् 86 मताङ्कैः सह तृतीयस्थाने। अभिवादये, अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। प्रधानमंत्री श्री नरेंद्र मोदी अद्य प्रातः 10 वादने राष्ट्रमंडल क्रीडा 2020 इत्यस्याः क्रीडायाः प्रतिभागिनां भारतीयदलेन सह आभासीयमाध्यमेन संवादं करिष्यति। प्रधानमन्त्रिणा सह संवादसमये क्रीडकानां प्रशिक्षकाः अपि भविष्यन्ति। प्रधानमन्त्रिणः एषः संवादः प्रमुखखेल आयोजनेषु भागग्रहणात् प्राक् क्रीडकान् प्रेरयितुं प्रयासः अस्ति। गतवर्षे प्रधानमंत्री टोक्यो ओलंपिक क्रीडायां प्रतिभागिनां दलैः सह टोक्यो पैरालम्पिक क्रीडायां प्रतिभागिनां भारतीय क्रीडकानां दलैः सह संवादं कृतवान् आसीत्। राष्ट्रमंडल क्रीडाः 2020 वर्षे बर्मिंघम इत्यत्र जुलाई मासस्य 28 दिनाङ्कात् आरभ्य अगस्त मासस्य 8 दिनाङ्कं यावत् आयोजयिष्यते, यस्यां भारतपक्षतः आहत्य 15,200 क्रीडां 1,40,100 स्पर्धायां भारतस्य प्रतिनिधित्वं करिष्यन्ति। प्रावृषः सत्रस्य तृतीय दिने अद्य लोकसभायां प्रश्नकालस्य शून्यकालस्य च अनन्तरं भारतीय अंटार्कटिक विधेयके चर्चा भविष्यति। एतच्च विधेयकम् अद्यैव पारितं करिष्यते। एतेन विधेयकेन अंटार्कटिकायां भारतस्य अनुसंधान गतिविधिभ्यः पर्यावरण संरक्षणाय च विनियमन संरचना प्रदानाय प्रस्तावः कृतः अस्ति। ऐषमः आयव्ययसत्रे च लोकसभायाम् उपस्थापितमासीत्। तत्रैव राज्यसभायां ह्यः सामूहिक संहार आयुध परिधान प्रणाली संशोधन विधेयके चर्चा आसीत्, अद्य अपि भविष्यति। शिवसेनायाः विधायकाः अयोग्याः इति याचिकायाम् उपरि उच्चतमन्यायालये अद्य वादश्रवणम् अस्ति। उच्चतमन्यायालये अद्य उद्धवस्य गणस्य याचिकायाम् अपि वादश्रवणमस्ति, यस्यां नवनिर्वाचितस्य अध्यक्षस्य राहुल नार्वेकरस्य निर्णये समाह्वानं कृतमस्ति। उत्तराखण्ड राज्ये अद्य अतिवृष्टेः आशंका अस्ति। ऋतुविभागेन अद्य 9 जनपदेषु रक्तसञ्चेतनम् अनुवर्तितम्। ऋतुविभागेन देहरादून, टिहरी, पौड़ी, नैनीताल, चंपावत, उधमसिंह नगर, हरिद्वार, बागेश्वर, पिथौरागढ़ जनपदेषु
अतिवृष्टेः संभावना प्रकटिता अस्ति। मुख्यमंत्री पुष्कर सिंह धामी सर्वान् जनपदाधिकारिणः सतर्कताम् अवधातुम् आपत्सम्बद्धं संकटं निराकर्तुं निर्देशं कृतवान्। देहरादून टिहरी इत्यनयोः सह अन्येषु नैकेषु जनपदेषु विद्यालयेषु शैक्षणिकसंस्थासु अवकाशः उद्घोषितः अस्ति। देशे सूच्यौषधकरणस्य मानं तीव्रतां भजते। कोविड महामारीं विरुध्य सर्वाधिक प्रभावी शस्त्ररूपेण सूच्यौषधकरणाभियानं देशे अधुना यावत् 200.69 सूच्यौषधानि दत्तानि सन्ति। तत्रैव सूच्यौषधकरणाभियानस्य 50-500तमे दिवसे 23 लक्षसंख्याकानि सूच्यौषधानि वितरितानि सन्ति। विदेशमन्त्रिणः एस जयशंकरस्य अध्यक्षतायाम् आयोजिते सर्वदलीयोपवेशने श्रीलङ्कायाः वर्तमानस्थितौ चर्चा अभवत्। नैकराजनीतिकदलानां नेतृभिः निवेदने सर्वदलीयोपवेशनस्य आयोजनम् एतत् अभवत्। तेनोक्तं यत् भारतेन स्वनिकटवर्तिदेशस्य सङ्कटस्थितौ हस्तक्षेपः करणीयः इति। श्रीलङ्कायां 7 दशकेषु स्वीय सर्वाधिकं गभीरार्थिकसङ्कटे अस्ति। प्रशासनविरुद्धं जनानां प्रदर्शनात् परं तत्र राजनीतिकसङ्कटम् उत्पद्यते। प्रशासनविरुद्धम् उग्रप्रदर्शनात् अनन्तरम् आर्थिकसङ्कटेन राजनीतिकसङ्कटम् अपि वर्धितमस्ति। One was a presentation which was done from a political perspective, from a foreign policy perspective, which explained to all the leaders the political turbulence in Sri Lanka, the economic crisis which was there, the debt situation, the support that India has given, $3.8 billion assistance. No other country has given this level of support to Sri Lanka this year. मंगलवासरे राष्ट्रपतिः रामनाथ कोविन्दः राष्ट्रपतिभवने इंडिया इस्लामिक कल्चरल सेंटर इत्यनेन आयोजिते चतुर्थे डॉक्टर एपीजे कलाम स्मारके व्याख्यानं कृतवान्। एतस्मिन् अवसरे तेन उक्तं यत् डॉक्टर कलामेन सह तस्य साधुता प्रसिद्धता च सम्पृक्ता अस्ति। देशस्य एतादृशे महति सुपुत्रे प्रत्येकं भारतीयः गर्वम् अनुभवति, यस्य देशं प्रति अतीव प्रेम आसीत्। राष्ट्रपतिः उक्तवान् यत् डॉक्टर कलामः इच्छति स्म यत् जनाः भारतस्य महतां विभूतीनां जीवनवृत्तं स्मरेयुः, नित्यम् अवगच्छेयुः च। सः वदति स्म यत् प्रत्येकं देशः यः अग्रे वर्धितः तस्मिन् अभियानस्य भावना भवति। अथ अस्माभिः सर्वैः अपि ऐक्यभावेन देशः इतोपि अग्रे वर्धनीयः। कलाम साहब के साथ 2 चीज़ें बड़े सहज तरीके से जुड़ी हुई हैं, और वे 2 चीज़ें हैं उनकी नेकी और उनकी शोहरत। उनकी नेकी से मुत्तसिर होकर लोगों ने इतना लिखा और कहा है कि अगर उन सबको इकट्ठा किया जाए तो कई वॉल्यूम्स की एक किताब बन जाएगी। कलाम साहब ने लिखा है कि मैं देशवासियों से भारत की महानता को समझने और उसे अपनाने की गुजारिश करता हूँ। वो कहते थे कि किसी भी ताकतवर मुल्क में 3 खास बातें होती हैं। पहली बात है कि जो कुछ मुल्क ने हासिल किया है उस पर फख्र करना। दूसरी बात है भाईचारा बनाए रखना, और तीसरी बात है मिलजुल कर काम करने की सलाहियत। वे चाहते थे कि हमारे देशवासी भारत के महान लोगों की कहानियों को अपनी यादों में ताज़ा रखें और उनसे नसीहत लें। अग्निवीर नियुक्ति प्रक्रिया विषये उत्पन्ने विवादे केन्द्रीय सूचना प्रसारण मंत्री अनुराग सिंह ठाकुरः विपक्षिदलैः प्रसृतं प्रमादं भ्रमं वा आलोचयत्। तेन सूचितं यत् जातिधर्म विषयक प्रमाणपत्राणां सम्बन्धे सेनायां नियुक्ति प्रक्रियायां परिवर्तनं नैव कृतमस्ति। करते हैं, झूठ बोलते हैं और झूठ के नए आयाम स्थापित करते हैं। सच्चाई ना जानते हुए युवाओं को गुमराह करने का काम इन्होंने किया, आग लगाने का काम इन्होंने पहले किया, और ये वही लोग हैं जिन्होंने पहले भी प्रशंसन सर्जिकल स्ट्राइक पर भी खड़े किए थे। कोई बदलाव नहीं है। जो जानकारी पहले प्राप्त की जाती थी वही जानकारी अब भी प्राप्त की जाती है, और लाखों युवाओं ने आवेदन किया है अग्निवीर बनने के लिए। ये अपने आप में दिखाता है कि विपक्ष का प्रोपेगेंडा, विशेष तौर पर आम आदमी पार्टी का झूठ, ये देश के सामने आया है।
ये लगातार झूठ बोलते हैं और आम आदमी पार्टी झूठ का राजनीति करती है। अभूतपूर्वेण आर्थिकसङ्कटेन अथ च राजनीतिकास्थिरतया ग्रस्ते श्रीलङ्कायाम् अद्य राष्ट्रपतिपदाय निर्वाचनमस्ति। राष्ट्रपतिनिर्वाचने रानिल विक्रमसिंघेः, दुल्लास अल्हाप्पेरुमा, अनुराग कुमारा दिसानायके इत्येतेषु त्रिषु नैर्वाचनिकी स्पर्धा अस्ति। अल्हाप्पेरुमा सिंहली बौद्ध राष्ट्रवादिनः अथ च सत्ताधारी दलस्य श्रीलङ्का पोडुजाना पेरामुना इत्यतः पृथक् जातस्य समूहस्य सदस्यः अस्ति। तत्रैव दिसानायके वामपन्थी जनता विमुक्ति पेरामुना इत्यस्य नेता अस्ति। 44 वर्षेषु प्रथमवारं संसत् प्रत्यक्षरूपेण राष्ट्रपतये निर्वाचनं करिष्यति। स्थापितायाः व्यवस्थायाः अनुसारेण जनता राष्ट्रपतेः निर्वाचनं करोति। संसदः सपाद 200 सदस्यैः चेष्यमाणः नूतनः राष्ट्रपतिः गोटाबाया इत्यस्य अवशिष्टकार्यकालं यावत् अर्थात् 24,200 नवम्बर मासं यावत् पदे भविष्यति। ब्रिटेन देशे कंजर्वेटिव नेतृषु प्रवर्तितस्य मतदानस्य चतुर्थचक्रे ऋषि सुनकः सर्वतः अधिकानि मतानि अवाप्तवान्। चतुर्थचक्रीये मतदाने ऋषि सुनकः 18,100 मतानि प्राप्तवान्। तत्रैव पेनी मोर्डण्टः 92 मतानि प्राप्य द्वितीयं स्थानं प्राप्तवती। विदेशमन्त्री लिज ट्रूसः 86 मतैः तृतीये स्थाने अवर्तत। अधुना प्रधानमन्त्रिपदाय ऋषि सुनकं समेत्य केवलं नेतृत्रयम् अवशिष्टम्। ध्यातव्यमस्ति अग्रिमे चरणे ऋषि सुनकस्य द्वन्द्वः पेनी मोर्डण्टः लिज ट्रूस इत्येताभ्यां भविष्यति। प्रायः 1.5 लक्षाधिकाः जनाः ब्रिटेन देशस्य अग्रिमप्रधानमन्त्रिणः निर्णयं करिष्यन्ति। अगस्त मासं यावत् दलसदस्यैः प्रयासाः विधास्यन्ते। अगस्त मासानन्तरं च अन्त्यचक्रे प्राप्तयोः द्वयोः नेत्रोः कश्चन एकः सितम्बर मासस्य 5 दिनाङ्के बोरिस जॉन्सनस्य स्थाने ब्रिटेन देशस्य अग्रिमप्रधानमन्त्रिरूपेण शपथं स्वीकरिष्यति। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भवेत्।